वाली महाराज एतस्य जन्म सप्तमे शतक के अवत बाल्यकाले मां शाश्वतेः मनसि देशभक्तिं जागृतवती। यदा प्राप्तवयस्कः आसीत् तदा सुल्तान् आदिल्शाहेः क्षेत्रं त्यक्त्वा अन्यं क्षेत्रं निर्मितवान्। तदा तस्य सनातनधर्मं प्रति प्रीतिः देशभक्ति च सर्वदा अविस्मरणीय। एषः महादानप्रतापः एतस्य जन्म षोडशे शतके अभवत्। एकस्मिन् समये मोगलराजा अक्बर् समस्तहिन्दुस्तानस्य राजा भक्तुम् इच्छति। रामप्रतापेन सह सन्धिं कर्तुम् आगच्छति, परन्तु रामप्रतापः तस्य विचारनियमान् न अङ्गीकरोति। वीरहिन्दूनां राजा इति चिरस्मरणीयः।